नाग स्तोत्रम। नाग पंचमी, मौना पंचमी या किसी भी माह की शुक्ल पंचमी पर नाग स्तोत्र का पाठ करने से सभी तरह के काल सर्प दोष, सर्प भय आदि से मुक्ति मिलती है। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तना विद्युदग्निभयं नास्ति लिखितं गृहमण्डलम्। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि शायि भगवान् यत्रास्ते हरिरीश्वरः। भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। अनन्तवासुकी शेष पद्मनाभं च कम्बलं शङ्खपाल धार्तराष्ट्र तक्षकं कालियं तथा। एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। तस्मै विषभयं नास्ति सर्वत्र विजयी भवेत्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। इति श्री नागस्तोत्रम्।